जानकीकान्तस्मरणं जय जय राम राम। एकोनपञ्चाशः सर्गः। ततः स कर्मणा तस्य विस्मितो भीमविक्रमः हनुमान् रोषतां राक्षः रक्षोधिपमवैक्षत। श्रीहरये नमः। ततः स कर्मणा तस्य विस्मितो भीमविक्रमः हनुमान् रोषतां राक्षः रक्षोधिपमवैक्षत। भ्राजमानं महार्घेण काञ्चनेन विराजत मुक्ताजालावृतेनाथा मकुटेन महाद्युतिं वज्रसंयोगसंयुक्तैः महार्घमणिविग्रहैः हेमैराभरणैश्चित्रैः मनसेव प्रकल्पितैः महार्घक्षोमसंवेदं रक्तचन्दनरोषितं स्वर्णलिप्तं विचित्राभिः विविधाभिश्च भक्तिभिः विवृतैः दर्शनीयैश्च रक्ताक्षैः भीमदर्शनैः दीप्ततीक्ष्णमहादंष्ट्रैः प्रलम्बदशनच्छदैः शिरोभिः दशभिर्वीरं भ्राजमानं मघोजसं नानाव्याळसमाकीर्णैः शिखरैरिव मन्दरं नीलाञ्जनजयप्रख्यं हारेणोरसिराजता पूर्णचन्द्राभवक्त्रेण सबलाकमिवाम्बुदं बाहुभिः बद्धकेयूरैः चन्दनोत्तमरूषितैः भ्राजमानाङ्गदैः पीनैः पञ्चशीर्षैर्वोरगैः महति स्फाटिके चित्रे रत्नसंयोगसंस्कृते उत्तमास्तरणास्तीर्णे सुपविष्टं वरासने अलङ्कृताभिरत्यर्थं प्रपदाभिः समन्ततः बालव्यजनहस्ताभिः आराधे समुपसेवितं दुर्धरेण प्रहस्तेन महापार्श्वेण रक्षसा मन्त्रिभिः मन्त्रतत्त्वज्ञैः निकुम्भेन च मन्त्रिणा उपोपविष्टं रक्षोभिः चतुर्भिः बलदर्पितैः कृष्णं परिवृतं लोकं चतुर्भिरिव सागरैः मन्त्रिभिः मन्त्रतत्त्वज्ञैः अन्यैश्च शुभबुद्धिभिः अन्वास्यमानं सजीवैः सुरैरिव सुरेश्वरम् अपश्यद्राक्षसपतिं हनुमानदितेजसं विष्टितं मेरुशिखरे सतोयमिव तोयदं सतैः सम्पीड्यमानोऽपि रक्षोभिः भीमविक्रमैः विस्मयं परमं गत्वा रक्षोधिपमवैक्षत। भ्राजमानं ततो दृष्ट्वा हनुमान् राक्षसेश्वरं मनसा चिन्तयामास तेजसा तस्य मोहितः अहो रूपमहो धैर्यम् अहो सत्त्वमहोद्युतिः अहो राक्षसराजस्य सर्वलक्षणयुक्तता यद्यधर्मो न बलवान् स्यादयं राक्षसेश्वरः स्यादयं सुरलोकस्य सशक्रस्याभिरक्षिता अस्य क्रूरैन्द्रसंशयैश्च कर्मभिः लोकगुत्सितैः तेन बिभ्यति खल्वस्मात् लोकाः सामरदानवाः अयं ह्युत्सहते क्रुद्धः कर्तुमेकार्णवं जगत् इति चिन्तां बहुविधाम् अकरोत् मतिमान् कपिः दृष्ट्वा राक्षसराजस्य प्रभावममितौजसः। श्रीहरये नमः। इति चिन्तां बहुविधाम् अकरोत् मतिमान् कपिः दृष्ट्वा राक्षसराजस्य प्रभावममितौजसः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे एकोनपञ्चाशः सर्गः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।
जय आञ्जनेयस्वामिनः जय